ॐ श्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणोऽभिभृविजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्ते तुदादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे वयं शुर ऐश्वर्यदीप्त्योः कुरशब्दे खुरछेदने मुरसंवेष्टने क्षुरविलेखने घुरभीमार्थशब्दयोः पुर अग्रगमने रुः उद्यमने त्रुः स्त्रुः तृंः हिंसार्थाः इषु इच्छायां मिषस्पर्धायां किरश्वैत्स्यक्रीडनयोः तिलस्नेहने चिलवसने चलविलसने इलस्वप्नक्षेपणयोः विलसंवरणे बिलभेदने णिलगहने इति एतान् धातून् वयं गते पाठे पठितवन्तः। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अतार्ण्ढाम् इति तृंहेस्तसस्तामि सिचः इडभावपक्षे लोपे हलन्तलक्षणवृद्धौ ढत्वधत्वष्टुत्वढलोपाः इति भावः। एवम् अस्तार्ढाम् अस्तार्ण्ढाम् अतार्ण्ढाम् इति एतावान् च भागः व्याख्यायाः गते पाठे दृष्टः। अयं पञ्चमः पाठः अस्माकं क्रमे तुदादिप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् तुदादिप्रकरणस्यास्य अस्माकं क्रमे तत्र षष्ठः पाठः आरब्धो भवति। अस्मिन् षष्ठे पाठे अग्रिमः धातुः अस्माकं सविधे अस्ति हिलभावकरणे इति। अस्य धातोः लट्लकारे रूपाणि भवन्ति। हिलति हिलतः हिलन्ति हिलसि हिलथः हिलथ हिलामि हिलावः हिलामः। लिटि जिहेल एवं खलु जिहेल जिहिलतुः अभ्यासे चर्चा कुहोश्चु अभ्यासे चर्चा इत्यादिकं स्मर्तव्यम्। जिहेल जिहिलतुः जिहिलुः जिहेलिथ जिहिलथुः जिहिल जिहेल जिहिलिव जिहिलिम। लुटि हेलिता हेलितारौ हेलितारः हेलितासि हेलितास्थः हेलितास्थ हेलितास्मि हेलितास्वः हेलितास्मः। लृटि हेलिष्यति हेलिष्यतः हेलिष्यन्ति हेलिष्यसि हेलिष्यथः हेलिष्यथ हेलिष्यामि हेलिष्यावः हेलिष्यामः। लोटि हिलतु हिलतात् हिलतां हिलन्तु हिल हिलतात् हिलतं हिलत हिलानि हिलाव हिलाम। लङि अहिलत् अहिलताम् अहिलन् अहिलः अहिलतम् अहिलत अहिलम् अहिलाव अहिलाम। विधिङि हिलेत् हिलेतां हिलेयुः हिलेः हिलेतं हिलेत हिलेयं हिलेव हिलेम। आशीर्लिङ्गि हिल्यात् हिल्यास्तां हिल्यासुः हिल्याः हिल्यास्तं हिल्यास्त हिल्यासं हिल्यास्व हिल्यास्म। समीचीनं। तदनन्तरं अग्रे लुङ् भवति। अहेलीत् अहेलिष्टाम् अहेलिषुः अहेलीः अहेलिष्टम् अहेलिष्ट अहेलिषम् अहेलिष्व अहेलिष्म। लृङि अहेलिष्यत् अहेलिष्यताम् अहेलिष्यन् अहेलिष्यः अहेलिष्यतम् अहेलिष्यत अहेलिष्यम् अहेलिष्याव अहेलिष्याम। सम्यक्। ततः अग्रे भवति धातुः
शिल शिल उञ्छे उञ्छनार्थे धातुद्वयम् इदं भवति। तत्र शिलधातोः आदौ रूपाणि वदामः। शिलति शिलति शिलतः शिलन्ति शिलसि शिलत्थः शिलथ शिलामि शिलावः शिलामः। लिटि शिशेल शिशिलतुः शिशिलुः शिशेलिथ शिशिलथुः शिशेल शिशिल शिशेल शिशिलिव शिशिलिम। लुटि शेलिता शेलितारौ शेलितारः शेलितासि शेलितास्थः शेलितास्थ शेलितास्मि शेलितास्वः शेलितास्मः। लृटि शेलिष्यति शेलिष्यतः शेलिष्यन्ति शेलिष्यसि शेलिष्यथः शेलिष्यथ शेलिष्यामि शेलिष्यावः शेलिष्यामः। लोटि शेलतु शेलतात् शेलतां शेलन्तु शेलशेलतात् शेलतं शेलत शेलानि शेलाव शेलामः। लङि अशेलत् अशेलताम् अशेलन् अशेलः अशेलतम् अशेलतः अशेलम् अशेलाव अशेलाम। विधिलिङि शेलेत् शेलेतां शेलेयुः शेलेः शेलेतं शेलेत शेलेयं शेलेव शेलेम। आशीर्लिङि शिल्यात् शिल्यास्तां शिल्यासुः शिल्याः शिल्यास्तं शिल्यास्त शिल्यासं शिल्यास्व शिल्यास्म। लुङि अशेलीत् अशेलिष्टाम् अशेलिषुः अशेलीः अशेलिष्टम् अशेलिष्ट अशेलिषम् अशेलिष्व अशेलिष्म। लृङि अशेलिष्यत् अशेलिष्यताम् अशेलिष्यन् अशेलिष्यः अशेलिष्यतम् अशेलिष्यत अशेलिष्यम् अशेलिष्याव अशेलिष्याम। ततः अग्रे शिल इति भवति। शोपदेशः अयं धातुः धात्वादेशः सः इति स्मर्तव्यम्। अयमपि उञ्छार्थक एव। ततः लटि सिलति सिलतः सिलन्ति सिलसि सिलथः सिलथः सिलामि सिलावः सिलामः। लिटि आदेशप्रत्यययोः इत्यपि स्मर्तव्यम्। सिशेल सिशिलतुः सिशिलुः सिशेलिथ सिशिलथुः सिशिला सिशेल सिशिलिव सिशिलिम। लुटि सेलिता सेलितारौ सेलितारः सेलितासि सेलितास्थः सेलितास्थ सेलितास्मि सेलितास्वः सेलितास्मः। लृटि सेलिष्यति सेलिष्यतः सेलिष्यन्ति सेलिष्यसि सेलिष्यथः सेलिष्यथ सेलिष्यामि सेलिष्यावः सेलिष्यामः। लोटि सिलतु सिलतात् सिलतां सिलन्तु सिलसिलतात् सिलतं सिलत सिलानि सिलाव सिलाम। लङि असिलत् असिलताम् असिलन् असिलः असिलतम् असिलत असिलम् असिलाव असिलाम। विधिलिङि सिलेत् सिलेतां सिलेयुः सिलेः सिलेतं सिलेत सिलेयं सिलेव सिलेम। आशीर्लिङि सिल्यात् सिल्यास्तां सिल्यासुः सिल्याः सिल्यास्तं सिल्यास्त सिल्यासं सिल्यास्व सिल्यास्म। लुङि असेलीत् असेलिष्टाम् असेलिषुः असेलीः असेलिष्टम् असेलिष्ट असेलिषम् असेलिष्व असेलिष्म। लृङि असेलिष्यत् असेलिष्यताम् असेलिष्यन् असेलिष्यः असेलिष्यतम् असेलिष्यत असेलिष्यम् असेलिष्याव असेलिष्याम। अग्रे धातुः भवति मिल श्लेषणे। श्लेषणार्थे अयं धातुः भवति। तत्र लटि मिलति मिलतः मिलन्ति मिलसि मिलथः मिलथ मिलामि मिलावः मिलामः। लिटि मिमेल मिमिलतुः मिमिलुः मिमेलिथ मिमिलथुः मिमिल मिमेल मिमिलिव मिमिलिम। लुटि मेलिता मेलितारो मेलितारः मेलितासि मेलितास्थः मेलितास्थ मेलितास्मि मेलितास्वः मेलितास्मः। लृटि मेलिष्यति मेलिष्यतः मेलिष्यन्ति मेलिष्यसि मेलिष्यथः मेलिष्यथ मेलिष्यामि मेलिष्यावः मेलिष्यामः। लोटि मिलतु मिलतात् मिलतां मिलन्तु मिलमिलतात् मिलतं मिलतमिलानि मिलाव मिलाम। लङि अमिलत् अमिलताम् अमिलन् अमिलः अमिलतम् अमिलत अमिलम् अमिलाव अमिलाम। विधिलिङि मिलेत् मिलेतां मिलेयुः मिलेः मिलेतं मिलेत मिलेयं मिलेव मिलेम। आशीर्लिङि मिल्यात् मिल्यास्तां मिल्यासुः मिल्याः मिल्यास्तं मिल्यास्त मिल्यासं मिल्यास्व मिल्यास्म। लुङि अमेलीत् अमेलिष्टाम् अमेलिषुः अमेलीः अमेलिष्टम् अमेलिष्ट अमेलिषम् अमेलिष्व अमेलिष्म। लृङि अमेलिष्यत् अमेलिष्यताम् अमेलिष्यन् अमेलिष्यः अमेलिष्यतम् अमेलिष्यत अमेलिष्यम् अमेलिष्याव अमेलिष्याम। समीचीनम्।
अग्रे धातुः भवति लिख अक्षरविन्यासे लेखनार्थे अयं धातुः भवति। लटि लिखति लिखतः लिखन्ति लिखसि लिखतः लिखथ लिखामि लिखावः लिखामः। लिटि लिलेख लिलिखथुः लिलिखतुः लिलिखुः लिलेखिथ लिलिखथुः लिलिख लिलेख लिलिखिव लिलिखिम। लुटि लेखिता लेखितारौ लेखितारः लेखितासि लेखितास्थः लेखितास्थ लेखितास्मि लेखितास्वः लेखितास्मः। लृटि लेखिष्यति लेखिष्यतः लेखिष्यन्ति लेखिष्यसि लेखिष्यथः लेखिष्यथ लेखिष्यामि लेखिष्यावः लेखिष्यामः। लोटि लिखतु लिखतात् लिखतां लिखन्तु लिख लिखतात् लिखतं लिखत लिखानि लिखाव लिखामः। लङि अलिखत् अलिखताम् अलिखन् अलिखः अलिखतम् अलिखत अलिखम् अलिखाव अलिखाम। विधिलिङि लिखेत लिखेतां लिखेयुः लिखेह लिखेतं लिखेत लिखेयं लिखेव लिखेम। आशिलिङि लिख्यात् लिख्यास्तं लिख्यास्त लिख्यासं लिख्यास्व लिख्यास्म लिख्या नैव लिख्या। आशिलिङि लिख्याः लिख्यास्तं लिख्यास् नैव लिख्यात् लिख्यास्तां लिख्यासुः लिख्याः लिख्यास्तं लिख्यास्त लिख्यासं लिख्यास्व लिख्यास्म। सम्यक्। लुङि अलेखीत् अलेखिष्टाम् अलेखिषुः अलेखीः अलेखिष्टम् अलेखिष्ट अलेखिषम् अलेखिष्व अलेखिष्म। लृङि अलेखिष्यत् अलेखिष्यताम् अलेखिष्यन् अलेखिष्यः अलेखिष्यतम् अलेखिष्यत अलेखिष्यम् अलेखिष्याव अलेखिष्याम। अग्रे वर्तते कुटकौटिल्ये कौटिल्यार्थकः भवति अग्रे धातुः। तत्र लटि कुटति कुटतः कुटन्ति कुटसि कुटथः कुटथ कुटामि कुटावः कुटामः। मूले उच्यते गाङ्गुटादिभ्यो ङणेत् ङणिनिङित् इति ङित्त्वम् अस्य धातोः इतः गाङ्गुटादिभ्यो ङणित् खलु। सूत्रमिदम् अस्माभिः पूर्वं पठितं खलु। कसूत्रार्थः तत्र उच्यते गाङ् इति धातुः अपि च कुटादयः सन्ति यद्धातवः तेभ्यः परतः यः ङित् णित् भिन्नः प्रत्ययः ङित् भिन्नः अथवा णित् भिन्नः प्रत्ययः स ङिद्वद् भवति इत्युच्यते। सम्यक्। आम् अतः मध्यमपुरुषस्य एकवचने तत्र चुकुटिथ इति दत्तं नाम चुकोटिथ इति न भवति इति भावः। एवं खलु इति विशेषः अत्रत्यः भवति। अत्र चुकोट चुकोट चुकुटतुः चुकुटुः चुकुटिथ इत्येव न तु चुकोटिथ। चुकुटिथ चुकुटथुः चुकुट चुकोट चुकुटिव चुकुटिम णित् भिन्नः ङित् भिन्नश्च। सम्यक् इति अवधानं कर्तव्यं। कथयति ङित् इति किं चुकोट अत्र णित् अस्ति परतः कः णल् इति भावः इत्येव विशेषः। अस्तु। लुटि कुटिता कुटिता कुटितारौ कुटितारः कुटितासि कुटितास्थः कुटितास्थः कुटितास्मि कुटितास्वः कुटितास्मः। समीचीनं। ततः लृटि कुटिष्यति कुटिष्यतः कुटिष्यन्ति कुटिष्यसि कुटिष्यथः कुटिष्यथ कुटिष्यामि कुटिष्यावः कुटिष्यामः। लोटि कुटतु कुटतात् कुटतां कुटन्तु कुटकुटतात् कुटतं कुटत कुटानि कुटाव कुटाम। लङि अकुटत् अकुटताम् अकुटन् अकुटः अकुटतम् अकुटत अकुटम् अकुटाव अकुटाम। विधिलिङि कुटेत् कुटेतां कुटेयुः कुटेः कुटेतं कुटेत कुटेयं कुटेव कुटेम। आशिलिङि कुट्यात् कुट्यास्तां कुट्यासुः कुट्याः कुट्यास्तं कुट्यास्त कुट्यासं कुट्यास्व कुट्यास्म। लुङि अकुटीत् अकुटिष्टाम् अकुटिषुः अकुटीः अकुटिष्टम् अकुटिष्ट अकुटिशम् अकुटिष्व अकुटिष्म। लृङि अकुटिष्यत् अकुटिष्यताम् अकुटिष्यन् अकुटिष्यः अकुटिष्यतम् अकुटिष्यत अकुटिष्यम् अकुटिष्याव अकुटिष्याम। सम्यक्। अग्रे धातुः वर्तते पुटः संश्लेषणे संश्लेषणार्थे अयं धातुः भवति।
एवं किल। तत्र पुटति पुटतः पुटन्ति पुटसि पुटत्थः पुटथ पुटामि पुटावः पुटामः लिटि अपि तदगाङ्गुटादिभ्यः ण्यते इति स्मर्तव्यम्। लिटि तत्र पुपोट पुपुटतुः पुपुटुः पुपोटिथ नैव पुपुटिथ इत्येव गाङ्गुटादिभ्यः ण्यते इति प्रवर्तनीयम्। पुपुटिथ पुपुटथुः पुपुट पुपोट पुपुटिव पुपुटिम इति इमानि रूपाणि भवन्ति। लुटि पुटिता पुटितारौ पुटितारः पुटितासि पुटितास्थः पुटितास्थः पुटितास्मि पुटितास्वः पुटितास्मः। लृटि पुटिष्यति पुटिष्यतः पुटिष्यन्ति पुटिष्यसि पुटिष्यत्थः पुटिष्यथः पुटिष्यामि पुटिष्यावः पुटिष्यामः। लोटि पुटतु पुटतात् पुटतां पुटन्तु पुटपुटतात् पुटतं पुटत पुटानि पुटाव पुटाम। लङि अपुटत् अपुटताम् अपुटन् अपुटः अपुटतम् अपुटता अपुटम् अपुटाव अपुटाम। विधिनि पुटेत् पुटेतां पुटेयुः पुटेः पुटेतं पुटेत पुटेयं पुटेव पुटेम। आशिलिङि पुट्यात् पुट्यास्तां पुट्यासुः पुट्याः पुट्यास्तं पुट्यास्ता पुट्यासं पुट्यास्व पुट्यास्म। ततः लुङि अपुटीत् अपुटिष्टाम् अपुटिषुः अपुटीः अपुटिष्टम् अपुटिष्ट अपुटिषम् अपुटिष्व अपुटिष्म। लृङि अपुटिष्यत् अपुटिष्यताम् अपुटिष्यन् अपुटिष्यः अपुटिष्यतम् अपुटिष्यत अपुटिष्यम् अपुटिष्याव अपुटिष्याम। सम्यक्। अग्रे वर्तते कुचसङ्कोचने सङ्कोचनार्थे अयं धातुः भवति। लटि कुचति कुचतः कुचन्ति कुचसि कुचथः कुचथ कुचामि कुचावः कुचामः। लिटि चुकोच चुकुचतुः चुकुचुः मध्यमपुरुष एकवचने गाङ्गुटादिभ्यः ण्यते स्मर्तव्यं। चुकुचिथ चुकुचथुः चुकुच चुकोच चुकुचिव चुकुचिम। लुटि कुचिता कुचितारौ कुचितारः कुचितासि कुचितास्थः कुचितास्थः कुचितास्मि कुचितास्वः कुचितास्मः। लृटि कुचिष्यति कुचिष्यतः कुचिष्यन्ति कुचिष्यसि कुचिष्यथः कुचिष्यथः कुचिष्यामि कुचिष्यावः कुचिष्यामः। लोटि कुचतु कुचतात् कुचतां कुचन्तु कुचकुचतात् कुचतं कुचत कुचानि कुचाव कुचाम। लङि अकुचत् अकुचताम् अकुचन् अकुचः अकुचतम् अकुचता अकुचम् अकुचाव अकुचाम। विधिनि कुचेत् कुचेतां कुचेयुः कुचेः कुचेतं कुचेत कुचेयं कुचेव कुचेम। आशिलिङि कुच्यात् कुच्यास्तां कुच्यासुः कुच्याः कुच्यास्तं कुच्यास्ता कुच्यासं कुच्यास्व कुच्यास्म। लङि अकुचीत् अकुचिष्टाम् अकुचिषुः अकुचीः अकुचिष्टम् अकुचिष्टा अकुचिषम् अकुचिष्व अकुचिष्म। लृङि अकुचिष्यत् अकुचिष्यताम् अकुचिष्यन् अकुचिष्यः अकुचिष्यतम् अकुचिष्यत अकुचिष्यम् अकुचिष्याव अकुचिष्याम। ततः गुज शब्दे इति अस्ति धातुः। गुजति गुजतः गुजन्ति गुजसि गुजथः गुजथ गुजामि गुजावः गुजामः। लिटि जुगोज जुगुजतुः जुगुचुः जुगुजिथ गाङ्गुटादिभ्यः ण्यते जुगुजथुः जुगुज जुगोज जुगुजिव जुगुजिम। लुटि गुजिता गुजितारौ गुजितारः गुजितासि गुजितास्थः गुजितास्थ गुजितास्मि गुजितास्वः गुजितास्मः। लृटि गुजिष्यति गुजिष्यतः गुजिष्यन्ति गुजिष्यसि गुजिष्यथः गुजिष्यथ गुजिष्यामि गुजिष्यावः गुजिष्यामः। लोटि गुजतु गुजतात् गुजतां गुजन्तु गुज गुजतात् गुजतं गुजत गुजानि गुजाव गुजाम। लङि अगुजत् अगुजताम् अगुजन् अगुजः अगुजतम् अगुजत अगुजम् अगुजाव अगुजाम। विधिनि गुजेत् गुजेतां गुजेयुः गुजेः गुजेतं गुजेत गुजेयं गुजेव गुजेम। आशिलिङि गुज्जात् गुज्जास्तां गुज्जासुः गुज्जाः गुज्जास्तं गुज्जास्त गुज्जासं गुज्जास्व गुज्जास्म। लुङि अगुजीत् अगुजिष्टाम् अगुजिषुः अगुजीः अगुजिष्टम् अगुजिष्ट अगुजिषम् अगुजिष्व अगुजिष्म। लृङि अगुजिष्यत् अगुजिष्यताम् अगुजिष्यन् अगुजिष्यन् अगुजिष्यः अगुजिष्यतम् अगुजिष्यत अगुजिष्यम् अगुजिष्याव अगुजिष्याम।
अग्रे धातुः भवति गुडरक्षायां, रक्षार्थकः भवति एषः धातुः। आम्, लिटि गुडति गुडतः गुडन्ति, गुडसि गुडथः गुडथ, गुडामि गुडावः गुडामः, लिटि जुगोड जुगुडतुः जुगुडुः जुगुडिथ जुगुडथुः जुगुड जुगोड जुगुडिव जुगुडिम, लुटि गुडिता गुडिता गुडितारो गुडितारः गुडितासि गुडितास्थः गुडितास्थ गुडितास्मि गुडितास्वः गुडितास्मः, लृटि गुडिष्यति गुडिष्यतः गुडिष्यन्ति गुडिष्यसि गुडिष्यत्थः गुडिष्यथ गुडिष्यामि गुडिष्यावः गुडिष्यामः, लोटि गुडतु गुडतातु गुडतां गुडन्तु गुडगुडतातु गुडतं गुडत गुडानि गुडाव गुडाम, लङि अगुडत् अगुडताम् अगुडन् अगुडः अगुडतम् अगुडत अगुडम् अगुडाव अगुडाम, विधिनि गुडेत् गुडेतां गुडेयुः गुडेः गुडेतं गुडेत गुडेयं गुडेव गुडेम, आशिलिङि गुड्यात् गुड्यास्तां गुड्यासुः गुड्याः गुड्यास्तं गुड्यास्ता गुड्यासं गुड्यास्व गुड्यास्म, लङि अगुडीत् अगुडिष्टाम् अगुडिषुः अगुडीः अगुडिष्टम् अगुडिष्ट अगुडिशम् अगुडिष्व अगुडिष्म, लृङि अगुडिष्यत् अगुडिष्यताम् अगुडिष्यन् अगुडिष्यः अगुडिष्यतम् अगुडिष्यत अगुडिष्यम् अगुडिष्याव अगुडिष्याम, ततः अग्रे धातुः भवति डिप डिपक्षेपे इति, डिपति डिपतः डिपन्ति डिपसि डिपथः डिपथ डिपामि डिपावः डिपामः, लिटि डिडेप डिडिपतुः डिडिपुः डिडिपिथ डिडिपथुः डिडिप डिडेप डिडिपिव डिडिपिम, एवं खलु। लुटि डिपिता डिपितारो डिपितारः डिपितासि डिपितास्थः डिपितास्थ डिपितास्मि डिपितास्वः डिपितास्मः, लृटि डिपिष्यति डिपिष्यतः डिपिष्यन्ति डिपिष्यसि डिपिष्यत्थः डिपिष्यथ डिपिष्यामि डिपिष्यावः डिपिष्यामः, लोटि डिपतु डिपतात् डिपतां डिपन्तु डिपडिपतात् डिपतं डिपत डिपानि डिपाव डिपाम, लङि अडिपत् अडिपताम् अडिपन् अडिपः अडिपतम् अडिपत अडिपम् अडिपाव अडिपाम, विधिनि डिपेत् डिपेतां डिपेयुः डिपेः डिपेतं डिपेत डिपेयं डिपेव डिपेम, आशिलिङि डिप्यात् डिप्यास्तां डिप्यासुः डिप्याः डिप्यास्तं डिप्यास्ता डिप्यासं डिप्यास्व डिप्यास्म, लङि अडिपीत् अडिपिष्टाम् अडिपिषुः अडिपीः अडिपिष्टम् अडिपिष्ट अडिपिषम् अडिपिष्व अडिपिष्म, लृङि अडिपिष्यत् अडिपिष्यताम् अडिपिष्यन् अडिपिष्यः अडिपिष्यतम् अडिपिष्यत अडिपिष्यम् अडिपिष्याव अडिपिष्याम, सम्यक्। अग्रे धातुः भवति छुरच्छेदने, नभूर्छुराम् इति न दीर्घः छुर्यात् इति, आशीलिङ्गः विशेषः उक्तः। अस्तु, लट आरभ्य रूपाणि वदामः। लटि छुरति छुरतः छुरन्ति छुरसि छुरथः छुरथ छुरामि छुरावः छुरामः, लिटि चुच्छोर चुच्छुरतुः चुच्छुरुः चुच्छुरिथ चुच्छुरथुः चुच्छुर चुच्छोर चुच्छुरिव चुच्छुरिम, लुटि छुरिता छुरितारु छुरितारः छुरितासि छुरितास्थः छुरितास्थ छुरितास्मि छुरितास्वः छुरितास्मः, सकर्मकः अयं धातुः। लृटि छुरिष्यति छुरिष्यतः छुरिष्यन्ति छुरिष्यसि छुरिष्यथः छुरिष्यथ छुरिष्यामि छुरिष्यावः छुरिष्यामः, लोटि छुरतु छुरतात् छुरतां छुरन्तु छुर छुरतात् छुरतं छुरत छुराणि छुराव छुराम, लङि अच्छुरत् अच्छुरताम् अच्छुरन् अच्छुरः अच्छुरतम् अच्छुरत अच्छुरम् अच्छुराव अच्छुराम, विधिनि छुरेत् छुरेतां छुरेयुः छुरेः छुरेतं छुरेत छुरेयं छुरेव छुरेम, आशिलिङि दीर्घनिषेधः स्मारित एव न भकुर्छुराम्, ततः छुर्यात् छुर्यास्तां छुर्यासुः छुर्याः छुर्यास्तं छुर्यास्त छुर्यासं छुर्यास्व छुर्यास्म, लुङि तत्र अछुरीत् अछुरिष्टाम् अछुरिषुः अछुरीः अछुरिष्टम् अछुरिष्ट अछुरिषम् अछुरिष्व अछुरिष्म, लृङि अछुरिष्यत् अछुरिष्यताम् अछुरिष्यन् अछुरिष्यः अछुरिष्यतम् अछुरिष्यत अछुरिष्यम् अछुरिष्याव अछुरिष्याम, सम्यक्। ततः अग्रे भवति धातुः स्फुट
विकसने इति अस्ति। तत्र लटि स्फुटति स्फुटतः स्फुटन्ति स्फुटसि स्फुटथः स्फुटथ स्फुटामि स्फुटावः स्फुटामः। लिटि तदेव षट्पूर्वाः खयः इत्यादिकं स्मर्तव्यं। पुस्फोट इति मूलेऽपि दत्तमस्ति रूपं। पुस्फोट पुस्फुटतुः पुस्फुटुः पुस्फुटिथ नामकादिभ्यो ङित्। पुस्फुटथुः पुस्फुटा। तत्र कुङ् शब्दे इति अस्ति खलु धातुः अग्रे एकाधिकचतुश्शतोत्तरसहस्रतमः धातुः अथवा एकाधिकचतुर्दशशततमः धातुः तावत्पर्यन्तः कुटादयः वर्तन्ते तावत्पर्यन्तम्। अतः सर्वत्रापि लिटः मध्यमपुरुषे गुणः न कर्तव्यः। कुतः सार्वधातुकमपि नैव ङिति च इति निषेधः प्रवर्तते। ङाङ्गुरादिभ्यो ङितितेन ङिद्वद् भावकारणात्। समीचीनं। तर्हि पुस्फुटिथ पुस्फुटथुः पुस्फुट पुस्फोट पुस्फुटिव पुस्फुटिम। सम्यक्। ततः अग्रे लुट् भवति। स्फुटिता स्फुटितारो स्फुटितारः स्फुटितासि स्फुटितास्थः स्फुटितास्थः स्फुटितास्मि स्फुटितास्वः स्फुटितास्मः। लृटि स्फुटिष्यति स्फुटिष्यतः स्फुटिष्यन्ति स्फुटिष्यसि स्फुटिष्यथः स्फुटिष्यथः स्फुटिष्यामि स्फुटिष्यावः स्फुटिष्यामः। लोटि स्फुटतु स्फुटतात् स्फुटतां स्फुटन्तु स्फुटस्फुटतात् स्फुटतं स्फुटत स्फुटानि स्फुटाव स्फुटाम। लङि अस्फुटत् अस्फुटताम् अस्फुटन् अस्फुटः अस्फुटतम् अस्फुटता अस्फुटम् अस्फुटाव अस्फुटाम। विधिलिङि स्फुटेत् स्फुटेतां स्फुटेयुः स्फुटेः स्फुटेतं स्फुटेत स्फुटेयं स्फुटेव स्फुटेम। आशीर्लिङि स्फुट्यात् स्फुट्यास्तां स्फुट्यासुः स्फुट्याः स्फुट्यास्तं स्फुट्यास्त स्फुट्यासं स्फुट्यास्व स्फुट्यास्म। लुङि अस्फुटीत् अस्फुटिष्टाम् अस्फुटिषुः अस्फुटीः अस्फुटिष्टम् अस्फुटिष्ट अस्फुटिषम् अस्फुटिष्व अस्फुटिष्म। लृङि अस्फुटिष्यत् अस्फुटिष्यताम् अस्फुटिष्यन् अस्फुटिष्यः अस्फुटिष्यतम् अस्फुटिष्यत अस्फुटिष्यम् अस्फुटिष्याव अस्फुटिष्याम। समीचीनं। ततः अग्रे धातुः भवति मुट इति। कस्मिन् अर्थे? मुट आक्षेपमर्दनयोः। आक्षेपार्थे मर्दने च अयं धातुः भवति। सकर्मकः। नाम तदेव आक्षेपमर्दनार्थे सकर्मकत्वमेव स्यात् इति भाति अर्थं दृष्ट्वा। अस्तु। मुटति मुटतः मुटन्ति मुटसि मुटथः मुटथ मुटामि मुटावः मुटामः। लिटि मुमोट मुमुटतुः मुमुटुः मुमुटिथ मुमुटथुः मुमुट मुमोट मुमुटिव मुमुटिम। लुटि मुटिता मुटितारो मुटितारः मुटितासि मुटितास्थः मुटितास्थ मुटितास्मि मुटितास्वः मुटितास्मः। लृटि मुटिष्यति मुटिष्यतः मुटिष्यन्ति मुटिष्यसि मुटिष्यथः मुटिष्यथ मुटिष्यामि मुटिष्यावः मुटिष्यामः। लोटि मुटतु मुटतात् मुटतां मुटन्तु मुटमुटतात् मुटतं मुटतं मुटानि मुटाव मुटाम। लङि अमुटत् अमुटताम् अमुटन् अमुटः अमुटतम् अमुटता अमुटम् अमुटाव अमुटाम। विधिलिङि मुटेत् मुटेतां मुटेयुः मुटेः मुटेतं मुटेत मुटेयं मुटेव मुटेम। आशीर्लिङि मुट्यात् मुट्यास्तां मुट्यासुः मुट्याः मुट्यास्तं मुट्यास्त मुट्यासं मुट्यास्व मुट्यास्म। लृङि अमुटीत् अमुटिष्टाम् अमुटिषुः अमुटीः क्षन्तव्यः। लुङि लुङि अमुटीत् अमुटिष्टाम् अमुटिषुः अमुटीः अमुटिष्टम् अमुटिष्ट अमुटिषम् अमुटिष्व अमुटिष्म। आशीर्लिङि नैव लृङ्लकारे अन्तिमे लकारे अमुटिष्यत् अमुटिष्यताम् अमुटिष्यन् अमुटिष्यः अमुटिष्यतम् अमुटिष्यत अमुटिष्यम् अमुटिष्याव अमुटिष्याम। अग्रे वर्तते
त्रुटच्छेदने इति तत्र कथयति वाभ्राषद्भ्राषद्भ्राषद्भ्रमुक्रमुक्रमुत्रसि त्रुटिलशः त्रुट् अपि अस्ति धातुष्ठि इकानिर्देशः कृतः अस्ति कथयति इति शन्वा त्रुट्यति त्रुटति अतः आदौ शनः पक्षे रूपाणि वदामः त्रुट्यति त्रुट्यतः त्रुट्यन्ति त्रुट्यसि त्रुट्यर्थः त्रुट्यथा त्रुट्यामि त्रुट्यावः त्रुट्यामः शस्य पक्षे नाम श इति विकरणपक्षे त्रुटति त्रुटतः त्रुटन्ति त्रुटसि त्रुटर्थः त्रुटथा त्रुटामि त्रुटावः त्रुटामः ततः लिटि तुत्रोट तुत्रुटतुः तुत्रुटुः तुत्रुटिथ तुत्रुटथुः तुत्रुट तुत्रोट तुत्रुटिव तुत्रुटिव लुटि त्रुटिता त्रुटितारौ त्रुटितारः त्रुटितासि त्रुटितास्थः त्रुटितास्थः त्रुटितास्मि त्रुटितास्वः त्रुटितास्मः लृटि त्रुटिष्यति त्रुटिष्यतः त्रुटिष्यन्ति त्रुटिष्यसि त्रुटिष्यथः त्रुटिष्यथ त्रुटिष्यामि त्रुटिष्यावः त्रुटिष्यामः लोटि शन् भविष्यति विकल्पेन शनः पक्षे त्रुट्यतु त्रुट्यता त्रुट्यतां त्रुट्यन्तु त्रुट्यतात त्रुट्यतं त्रुट्यत त्रुट्याणि नैव त्रुट्यानि त्रुट्याव त्रुट्याम पक्षे त्रुटतु त्रुटतात त्रुटन्तु त्रुटतात त्रुटत त्रुटानि त्रुटाव त्रुटाम लङि शनः पक्षे अत्रुट्यत् अत्रुट्यताम् अत्रुट्यन् अत्रुट्यः अत्रुट्यतम् अत्रुट्यत अत्रुट्यम् अत्रुट्याव अत्रुट्याम शस्य पक्षे अत्रुटत् अत्रुटत् अत्रुटताम् अत्रुटन् अत्रुटः अत्रुटतम् अत्रुटत अत्रुटम् अत्रुटाव अत्रुटाम विधिलिङि शनः पक्षे त्रुट्येत् त्रुट्येतां त्रुट्येयुः त्रुट्येः त्रुट्येतं त्रुट्येत त्रुट्येयं त्रुट्येव त्रुट्येम शस्य पक्षे त्रुटेत् त्रुटेतां त्रुटेयुः त्रुटेः त्रुटेतं त्रुटेत त्रुटेयं त्रुटेव त्रुटेम आशिलिङि त्रुट्यात् त्रुट्यास्तां त्रुट्यासुः त्रुट्याः त्रुट्यास्तं त्रुट्यास्त त्रुट्यासं त्रुट्यास्व त्रुट्यास्म लुङि अत्रुटीत् अत्रुटिष्टाम् अत्रुटिषुः अत्रुटीः अत्रुटिष्टम् अत्रुटिष्ट अत्रुटिषम् अत्रुटिष्व अत्रुटिष्म लृङि अत्रुटिष्यत् अत्रुटिष्यताम् अत्रुटिष्यन् अत्रुटिष्यः अत्रुटिष्यतम् अत्रुटिष्यत अत्रुटिष्यम् अत्रुटिष्याव अत्रुटिष्याम इति इमानि रूपाणि भवन्ति ततः अग्रे धातुः भवति तुट कलहकर्मणि कलहकर्मण्यर्थे अयं धातुः भवति तुटति तुतोट इति रूपद्वयं दत्तं वर्तते तुटिता इत्यपि अस्ति वदामः रूपाणि तुटति तुटतः तुटन्ति तुटसि तुटथः तुटथ तुटामि तुटावः तुटामः लिटि तुतोट तुतुटतुः तुतुटुः तुतुटिथ तुतुटथुः तुतुटा तुतोट तुतुटिव तुतुटिम लुटि तुटिता तुटितारौ तुटितारः तुटितासि तुटितास्थः तुटितास्थः तुटितास्थ तुटितास्मि तुटितास्वः तुटितास्मः लृटि तुटिष्यति तुटिष्यतः तुटिष्यन्ति तुटिष्यसि तुटिष्यथः तुटिष्यथ तुटिष्यामि तुटिष्यावः तुटिष्यामः लोटि तुटतु तुटतात तुटतां तुटन्तु तुटतुटतात तुटतं तुटत तुटानि तुटाव तुटाम लङि अतुटत् अतुटताम् अतुटन् अतुटः अतुटतम् अतुटत अतुटम् अतुटाव अतुटाम विधिः तुटेत् तुटेतां तुटेयुः तुटेः तुटेतं तुटेत तुटेयं तुटेव तुटेम आशिलिङि तुट्यात् तुट्यास्तां तुट्यासुः तुट्याः तुट्यास्तं तुट्यास्त तुट्यासं तुट्यास्व तुट्यास्म लुङि अतुटीत् अतुटिष्टाम् अतुटिषुः अतुटीः अतुटिष्टम् अतुटिष्ट अतुटिषम् अतुटिष्व अतुटिष्म लृङि अतुटिष्यत् अतुटिष्यताम् अतुटिष्यन् अतुटिष्यः अतुटिष्यतम् अतुटिष्यत अतुटिष्यम् अतुटिष्याव अतुटिष्याम समीचीनं ततः अग्रे अस्ति धातुद्वयं चुटच्छुटच्छेदने छेदनार्थे रूपद्वयं वर्तते एतद् अस्माकं नाम मम मातृभाषायाम् अस्मिन्नेव अर्थे अस्य धातोः प्रयोगः अस्ति चुटण इति वदन्ति एवं खलु अस्तु सकर्मकः
चुटति चुटतः चुटन्ति चुटसि चुटत्थः चुटथ चुटामि चुटावः चुटामः लिटि चुचोट चुचुटतुः चुचुटुः चुचुटिथ चुचुटथुः चुचुट चुचोट चुचुटिव चुचुटिम लुटि चुटिता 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 चुटितारौ चुटितारः चुटितासि चुटितास्थः चुटितास्थ चुटितास्मि चुटितास्वः चुटितास्मः लृटि चुटिष्यति चुटिष्यतः चुटिष्यन्ति चुटिष्यसि चुटिष्यत्थः चुटिष्यथ चुटिष्यामि चुटिष्यावः चुटिष्यामः लोटि चुटतु चुटतात् चुटतां चुटन्तु चुटचुटतात् चुटतं चुटत चुटानि चुटाव चुटाम लङि अचुटत् अचुटताम् अचुटन् अचुटः अचुटतम् अचुटत अचुटम् अचुटाव अचुटाम आशे नैव अस्मिन् विधिलिङ्गि चुटेत् चुटेतां चुटेयुः चुटेः चुटेतं चुटेत चुटेयं चुटेव चुटेम आशीर्लिङ्गि चुट्यात् चुट्यास्तां चुट्यासुः चुट्याः चुट्यास्तं चुट्यास्ता चुट्यासं चुट्यासो चुट्यास्म लुङि अचुटीत् अचुटिष्टाम् अचुटिषुः अचुटीः अचुटिष्टम् अचुटिष्टा अचुटिषम् अचुटिष्व अचुटिष्म लृङि अचुटिष्यत् अचुटिष्यताम् अचुटिष्यन् अचुटिष्यः अचुटिष्यतम् अचुटिष्यत अचुटिष्यम् अचुटिष्याव अचुटिष्याम ततः अग्रे छुट इत्यपि अस्ति खलु अस्मिन्नेव अर्थे अतः तस्य रूपाणि अपि वदामः छुटति छुटतः छुटन्ति छुटसि छुटत्थः छुटथ छुटामि छुटावः छुटामः लिटि चुच्छोट चुच्छुटतुः चुच्छुटुः चुच्छुठित चुच्छुटथुः चुच्छुट चुच्छोट चुच्छुटिव चुच्छुटिम लुटि छुटिता छुटितारो छुटितारः छुटितासि छुटितास्थः छुटितास्थ छुटितास्मि छुटितास्वः छुटितास्मः लृटि छुटिष्यति छुटिष्यत्तः छुटिष्यन्ति छुटिष्यसि छुटिष्यत्थः छुटिष्यथ छुटिष्यामि छुटिष्यावः छुटिष्यामः लोटि छुटतु छुटतात् छुटतां छुटन्तु छुटछुटतात् छुटतं छुटत छुटानि छुटाव छुटाम लङि अछुट अछुटत् अछुटताम् अछुटन् अछुटः अछुटतम् अछुटत अछुटम् अछुटाव अछुटाम विधिलिङ्गि छुटेत् छुटेतां छुटेयुः छुटेः छुटेतं छुटेत छुटेयं छुटेव छुटेम आशीर्लिङ्गि छुट्यात् छुट्यास्तां छुट्यासुः छुट्याः छुट्यास्तं छुट्यास्त छुट्यासं छुट्यास्व छुट्यास्म सम्यक् ततः लुङि अच्छुटीत् अच्छुटिष्टाम् अच्छुटिषुः अच्छुटीः अच्छुटिष्टम् अच्छुटिष्ट अच्छुटिषम् अच्छुटिष्व अच्छुटिष्म लृङि अच्छुटिष्यत् अच्छुटिष्यताम् अच्छुटिष्यन् अच्छुटिष्यः अच्छुटिष्यतम् अच्छुटिष्यत अच्छुटिष्यम् अच्छुटिष्याव अच्छुटिष्याम सम्यक् ततः अग्रे भवति धातुः जुड इति जुडबन्धने जुडति जुडतः जुडन्ति जुडसि जुडथः जुडथ जुडामि जुडावः जुडामः लिटि जुजोड जुजुटतुः जुजुडुः जुजुडिथ जुजुडथुः जुजुड जुजोड जुजुडिव जुजुडिम लुटि जुडिता जुडितारो जुडितारः जुडितासि जुडितास्थः जुडितास्थ जुडितास्मि जुडितास्वः जुडितास्मः लृटि जुडिष्यति जुडिष्यतः जुडिष्यन्ति जुडिष्यसि जुडिष्यथः जुडिष्यथ जुडिष्यामि जुडिष्यावः जुडिष्यामः लोटि जुडतु जुडतात् जुडतां जुडन्तु जुडजुडतात् जुडतं जुडत जुडानि जुडाव जुडाम लङि अजुडत् अजुडताम् अजुडन् अजुडः अजुडतम् अजुडत अजुडम् अजुडाव अजुडाम विधिलिङ्गि जुडेत् जुडेतां जुडेयुः जुडेः जुडेतं जुडेत जुडेयं जुडेव जुडेम आशीर्लिङ्गि जुड्यात् जुड्यास्तां जुड्यासुः जुड्याः जुड्यास्तं जुड्यास्त जुड्यासं जुड्यास्व जुड्यास्म लुङि अजुडीत् अजुडिष्टाम् अजुडिषुः अजुडीः अजुडिष्टम् अजुडिष्ट अजुडिषम् अजुडिष्व अजुडिष्म लृङि अजुडिष्यत् अजुडिष्यताम् अजुडिष्यन् अजुडिष्यः अजुडिष्यतम् अजुडिष्यत अजुडिष्यम् अजुडिष्याव अजुडिष्याम ततः अग्रे धातुः वर्तते कड मदे मदार्थकः धातुः भवति कड इति कडति कडतः कडन्ति कडसि कडथः कडथ कडामि कडावः कडामः लिटि चकाड चकडतुः चकडुः चकडिथ
आम् अयमेव खलु जुड अनन्तरं कड चकडिथ चकडथुः चकड चकाड चकड चकडिव चकडिम अणुत्तमो इत्यपि स्मर्तव्यं मध्यमपुरुषे एकवचने ङाङ्टादिभ्योऽणिङ् अथवा तत्तद्वचने ङाङ्गुट तत्तन्निमित्ते सति ङाङ्टादिभ्योऽणिङ् इत्यपि स्मर्तव्यमेव अस्तु लुटि कडिता कडितारो कडितारः कडितासि कडितास्थः कडितास्थ कडितास्मि कडितास्वः कडितास्मः लृटि कडिष्यति कडिष्यतः कडिष्यन्ति कडिष्यसि कडिष्यथः कडिष्यथ कडिष्यामि कडिष्यावः कडिष्यामः लोटि कडतु कडतात् कडतां कडन्तु कडकडतात् कडतं कडत कडानि कडाव कडाम लङि अकडत् अकडताम् अकडन् अकडः अकडतम् अकडत अकडम् अकडाव अकडाम विधिनि कडेत् कडेतां कडेयुः कडेः कडेतं कडेत कडेयं कडेव कडेम आशीलिङि कड्यात् कड्यास्तां कड्यासुः कड्याः कड्यास्तं कड्यास्त कड्यासं कड्यास्व कड्यास्म लुङि अकडीत् अकडिष्टाम् अकडिषुः अकडीः अकडिष्टम् अकडिष्ट अकडिशम् अकडिष्व अकडिष्म लृङि अकडिष्यत् अकडिष्यताम् अकडिष्यन् अकडिष्यः अकडिष्यतम् अकडिष्यत अकडिष्यम् अकडिष्याव अकडिष्याम समीचीनम् अग्रे धातुः भवति लुट संश्लेषणे इति अस्य रूपाणि कथयामः लुटति लुटतः लुटन्ति लुटसि लुटथः लुटथ लुटामि लुटावः लुटामः सम्यक् ततः लिटि लुलोट लुलुटतुः लुलुटुः लुलुटिथ लुलुटथ लुलुटथुः लुलुट लुलोट लुलुटिव लुलुटिम लुटि लुटिता लुटितारो लुटितारः नैव आम् नाम लुट्लकारे इति भावः अस्तु लुटिता लुटितारो लुटितारः लुटितासि लुटितास्थः लुटितास्थ लुटितास्मि लुटितास्वः लुटितास्मः लृटि लुटिष्यति लुटिष्यतः लुटिष्यन्ति लुटिष्यसि लुटिष्यथः लुटिष्यथ लुटिष्यामि लुटिष्यावः लुटिष्यामः लोटि लुटतु लुटतात् लुटतां लुटन्तु लुट लुटतात् लुटतं लुटत लुटानि लुटाव लुटाम लङि अलुटत् अलुटताम् अलुटन् अलुटः अलुटतम् अलुटता अलुटम् अलुटाव अलुटाम विधिलिङि लुटेत् लुटेतां लुटेयुः लुटेः लुटेतं लुटेत लुटेयं लुटेव लुटेम आशीलिङि लुट्यात् लुट्यास्तां लुट्यासुः लुट्याः लुट्यास्तं लुट्यास्त लुट्यासं लुट्यास्व लुट्यास्म लुङि अलुटीत् अलुटिष्टाम् अलुटिषुः अलुटीः अलुटिष्टम् अलुटिष्टा अलुटिषम् अलुटिष्व अलुटिष्म लृङि अलुटिष्यत् अलुटिष्यताम् अलुटिष्यन् अलुटिष्यः अलुटिष्यतम् अलुटिष्यत अलुटिष्यम् अलुटिष्याव अलुटिष्याम सम्यक् ततः अग्रे धातुः भवति क्रीड घनत्वे घनत्वार्थे अयं धातुः भवति नाम दार्ढ्यविशेषः घनत्वम् आम् तत्र क्रीडति क्रीडतः क्रीडन्ति क्रीडसि क्रीडथः क्रीडथ क्रीडामि क्रीडावः क्रीडामः व्याख्याता कथयति मूले कथयति घनत्वं सान्द्रता एवं सान्द्रत्वम् अपि तदेव नाम सघनत्वधर्मविशेषः सघनत्वगुणविशेषः लिटः रूपं कथयति चकर्ड लुटः क्रीडितः अस्तु क्रीडति क्रीडतः क्रीडन्ति क्रीडसि क्रीडथः क्रीडथ क्रीडामि क्रीडावः क्रीडामः लिटि चकर्ड चक्रीडतुः चक्रीडुः चक्रीडिथ चक्रीडथुः चक्रीड चकर्ड चक्रीडिव चक्रीडिम लुटि क्रीडिता क्रीडितारो क्रीडितारः क्रीडितासि क्रीडितास्थः क्रीडितास्थ क्रीडितास्मि क्रीडितास्वः क्रीडितास्मः लृटि क्रीडिष्यति क्रीडिष्यतः क्रीडिष्यन्ति क्रीडिष्यसि क्रीडिष्यथः क्रीडिष्यथ क्रीडिष्यामि क्रीडिष्यावः क्रीडिष्यामः लोटि क्रीडतु क्रीडतात् क्रीडतां क्रीडन्तु क्रीड क्रीडतात् क्रीडतं क्रीडत क्रीडानि क्रीडाव क्रीडाम लङि अक्रीडत् अक्रीडताम् अक्रीडन् अक्रीडः अक्रीडतम् अक्रीडत अक्रीडम् अक्रीडाव अक्रीडाम विधिलिङि क्रीडेत् क्रीडेतां क्रीडेयुः क्रीडेः क्रीडेतं क्रीडेत क्रीडेयं क्रीडेव क्रीडेम आशीलिङि
कृड्यात् कृड्यास्तां कृड्यासुः कृड्याः कृड्यास्तं कृड्यास्त कृड्यासं कृड्यास्व कृड्यास्म लुङि अक्रीडीत् अक्रीडिष्टाम् अक्रीडिषुः अक्रीडीः अक्रीडिष्टम् अक्रीडिष्टा अक्रीडिषम् अक्रीडिष्व अक्रीडिष्म लृङि अक्रीडिष्यत् अक्रीडिष्यताम् अक्रीडिष्यन् अक्रीडिष्यः अक्रीडिष्यतम् अक्रीडिष्यता अक्रीडिष्यम् अक्रीडिष्याव अक्रीडिष्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते कुडबाल्ये। बाल्यार्थे अयं धातुः वर्तते अकर्मकः। कुडति कुडतः कुडन्ति कुडसि कुडथः कुडथ कुडामि कुडावः कुडामः लिटि चुकोड चुकुडतुः चुकुडुः चुकुडिथ चुकुडुथुः चुकुड चुकोड चुकुडिव चुकुडिम लुटि कुडिता कुडितारु कुडितारः कुडितासि कुडितास्थः कुडितास्थः कुडितास्मि कुडितास्वः कुडितास्मः। सम्यक्। ततः लिटि चुकोड चुकुडतुः चुकुडुः चुकुडिथ चुकुडथुः चुकुड चुकोड चुकुडिव चुकुडिम लुटि कुडिता कुडितारौ कुडितारः कुडितासि कुडितास्थः कुडितास्थः कुडितास्मि कुडितास्वः कुडितास्मः लृटि कुडिष्यति कुडिष्यतः कुडिष्यन्ति कुडिष्यसि कुडिष्यथः कुडिष्यथ कुडिष्यामि कुडिष्यावः कुडिष्यामः लोटि कुडतु कुडतात् कुडतां कुडन्तु कुड कुडतात् कुडतं कुडत कुडानि कुडाव कुडाम लनि अकुडत् अकुडताम् अकुडन् अकुडः अकुडतम् अकुडत अकुडम् अकुडाव अकुडाम विधिः कुडेत् कुडेतां कुडेयुः कुडेः कुडेतं कुडेत कुडेयं कुडेव कुडेम आशीलिङ्गि कुड्यात् कुड्यास्तां कुड्यासुः कुड्याः कुड्यास्तं कुड्यास्ता कुड्यासं कुड्यास्व कुड्यास्म ततः लुङि अकुडीत् अकुडिष्टाम् अकुडिषुः अकुडीः अकुडिष्टम् अकुडिष्ट अकुडिशम् अकुडिष्व अकुडिष्म लृङि अकुडिष्यत् अकुडिष्यताम् अकुडिष्यन् अकुडिष्यः अकुडिष्यतम् अकुडिष्यत अकुडिष्यम् अकुडिष्याव अकुडिष्याम ततः अग्रे धातुः वर्तते पुड। अयं धातुः उत्सर्गार्थे वर्तते। उत्सर्गः च कः भवति इति वयं पूर्वं पठितवन्तः स्मः। अस्तु। पुडति पुडतः पुडन्ति पुडसि पुडथः पुडथ पुडामि पुडावः पुडामः लिटि पुपोड पुपुडतुः पुपुडुः पुपुडिथ पुपुडथुः पुपुड पुपोड पुपुडिव पुपुडिम लुटि पुडिता पुडितारौ पुडितारः पुडितासि पुडितास्थः पुडितास्थः पुडितास्मि पुडितास्वः पुडितास्मः लृटि पुडिष्यति पुडिष्यतः पुडिष्यन्ति पुडिष्यसि पुडिष्यथः पुडिष्यथ पुडिष्यामि पुडिष्यावः पुडिष्यामः लोटि पुडतु पुडतात् पुडतां पुडन्तु पुड पुडतात् पुडतं पुडत पुडानि पुडाव पुडाम लङि अपुडत् अपुडताम् अपुडन् अपुडः अपुडतम् अपुडत अपुडम् अपुडाव अपुडाम विधिः पुडेत् पुडेतां पुडेयुः पुडेः पुडेतं पुडेत पुडेयं पुडेव पुडेम आशीलिङ्गि पुड्यात् पुड्यास्तां पुड्यासुः पुड्याः पुड्यास्तं पुड्यास्त पुड्यासं पुड्यास्व पुड्यास्म लुङि अपुडीत् अपुडिष्टाम् अपुडिषुः अपुडीः अपुडिष्टम् अपुडिष्ट अपुडिशम् अपुडिष्व अपुडिष्म लृङि अपुडिष्यत् अपुडिष्यताम् अपुडिष्यन् अपुडिष्यः अपुडिष्यतम् अपुडिष्यत अपुडिष्यम् अपुडिष्याव अपुडिष्याम अग्रे धातुः भवति घुटप्रतिघाते। सम्यक्। लटि घुटति घुटतः घुटन्ति घुटसि घुटथः घुटथ घुटामि घुटावः घुटामः लिटि जुघोट जुघुटतुः जुघुटुः जुघुटिथ जुघुटथुः जुघुट जुघोट जुघुटिव जुघुटिम लुटि घुटिता घुटितारौ घुटितारः घुटितासि घुटितास्थः घुटितास्थ घुटितास्मि घुटितास्वः घुटितास्मः लृटि घुटिष्यति घुटिष्यतः घुटिष्यन्ति घुटिष्यसि घुटिष्यथः घुटिष्यथ घुटिष्यामि घुटिष्यावः घुटिष्यामः लोटि घुटतु घुटतात् घुटतां घुटन्तु घुट घुटतात् घुटतं घुटत घुटानि घुटाव घुटाम लङि अघुटत् अघुटताम् अघुटन् अघुटः अघुटतम् अघुटत अघुटम् अघुटाव अघुटाम विधिङि घुटेत् घुटेतां घुटेयुः घुटेः घुटेतं घुटेत घुटेयं घुटेव घुटेम आशीलिङि घुट्यात् घुट्यास्तां घुट्यासुः घुट्याः घुट्यास्तं घुट्यास्त घुट्यासं घुट्यास्व घुट्यास्म लुङि
अघुटीत अघुटिष्टाम अघुटिषुः अघुटीः अघुटिष्टम अघुटिष्टा अघुटिषम अघुटिष्व अघुटिष्म लृङि अघुटिष्यत् अघुटिष्यताम अघुटिष्यन् अघुटिष्यः अघुटिष्यतम अघुटिष्यता अघुटिष्यम् अघुटिष्याव अघुटिष्याम इति इमानि रूपाणि भवन्ति। सम्यक्। अग्रे धातुः भवति तुड इति। तुड तोडने, तोडनार्थे नाम तद् त्रोटनविशेषार्थे अर्थः पूर्वं पठितः खलु, तस्मिन् अर्थे अयं धातुः भवति। तदेव कथयन् अस्ति तोडनं भेदः। तोडनम् अर्थात् भेदः। हिन्दीभाषायाम् अथवा बह्वीषु भाषासु एषः धातुः यथावत् एवमेव प्रयुज्यते। तोडना इति हिन्द्यामपि अस्ति। तोडनं भेदः। अस्तु। आम्, तर्हि लटि तुडति तुडतः तुडन्ति तुडसि तुडथः तुडथ तुडामि तुडावः तुडामः। लिटि तुतोड तुतुडतुः तुतुडुः तुतोड तुतुडिथ तुतुडथुः तुतुडा तुतोड तुतुडिव तुतुडिम। लुटि तुडिता तुडितारो तुडितारः तुडितासि तुडितास्थः तुडितास्थ तुडितास्मि तुडितास्वः तुडितास्मः। लृटि तुडिष्यति तुडिष्यतः तुडिष्यन्ति तुडिष्यसि तुडिष्यथः तुडिष्यथ तुडिष्यामि तुडिष्यावः तुडिष्यामः। लोटि तुडतु तुडतात तुडतां तुडन्तु तुडतुडतात तुडतं तुडत तुडानि तुडाव तुडाम। लङि अतुडत् अतुडताम् अतुडन् अतुडः अतुडतम् अतुडता अतुडम् अतुडाव अतुडाम। विधिलिङि तुडेत् तुडेतां तुडेयुः तुडेः तुडेतं तुडेत तुडेयं तुडेव तुडेम। आशिलिङि तुड्यात् तुड्यास्तां तुड्यासुः तुड्याः तुड्यास्तं तुड्यास्त तुड्यासं तुड्यास्व तुड्यास्म। लुङि अतुडीत् अतुडिष्टाम् अतुडिषुः अतुडीः अतुडिष्टम् अतुडिष्ट अतुडिषम् अतुडिष्व अतुडिष्म। लृङि अतुडिष्यत् अतुडिष्यताम् अतुडिष्यन् अतुडिष्यः अतुडिष्यतम् अतुडिष्यत अतुडिष्यम् अतुडिष्याव अतुडिष्याम। समीचीनं। ततः अग्रे वर्तते धातुः थुडसंवरणे। संवारणार्थे तद्धातुद्वयं भवति। थुडति तुथोड तुस्थोड इति एतद् उक्तवान् अस्ति व्याख्याता मूले। अस्तु। आदौ थुड धातोः रूपाणि वदामः। लटि थुडति थुडतः थुडन्ति थुडसि थुडथः थुडथ थुडामि थुडावः थुडामः। लिटि तुथोड तुथुडतुः तुथुडुः तुथुडिथ तुथुडथुः तुथुडा तुथोड तुथुडिव तुथुडिम। ततः अग्रे लुट्लकारः भवति। थुडिता थुडितारौ थुडितारः थुडितासि थुडितास्थः थुडितास्था थुडितास्मि थुडितास्वः थुडितास्मः। लृटि थुडिष्यति थुडिष्यतः थुडिष्यन्ति थुडिष्यसि थुडिष्यथः थुडिष्यथ थुडिष्यामि थुडिष्यावः थुडिष्यामः। लोटि थुडतु थुडतात् थुडतां थुडन्तु थुडथुडतात् थुडतं थुडत थुडानि थुडाव थुडाम। लङि अथुडत् अथुडताम् अथुडन् अथुडः अथुडतम् अथुडत अथुडम् अथुडाव अथुडाम। विधिलिङि थुडेत् थुडेतां थुडेयुः थुडेः थुडेतं थुडेत थुडेयं थुडेव थुडेम। आशिलिङि थुड्यात् थुड्यास्तां थुड्यासुः थुड्याः थुड्यास्तं थुड्यास्त थुड्यासं थुड्यास्व थुड्यास्म। लुङि अथुडीत् अथुडिष्टाम् अथुडिषुः अथुडीः अथुडिष्टम् अथुडिष्ट अथुडिषम् अथुडिष्व अथुडिष्म। लृङि अथुडिष्यत् अथुडिष्यताम् अथुडिष्यन् अथुडिष्यः अथुडिष्यतम् अथुडिष्यत अथुडिष्यम् अथुडिष्याव अथुडिष्याम। अग्रे स्थुड धातोः रूपाणि वदामः। तत्र लटि स्थुडति स्थुडतः स्थुडन्ति स्थुडसि स्थुडथः स्थुडथ स्थुडामि स्थुडावः स्थुडामः। लिटि तुस्थोड तुस्थुडतुः तुस्थुडुः तुस्थुडिथ तुस्थुडतुः तुस्थुड तुस्थोड तुस्थुडिव तुस्थुडिम। लुटि स्थुडिता स्थुडितारो स्थुडितारः स्थुडितासि स्थुडितास्थः स्थुडितास्थ स्फुटितास्मि स्फुटितास्वः स्फुटितास्मः। लृटि
स्थुडिष्यति स्थुडिष्यतः स्थुडिष्यन्ति स्थुडिष्यसि स्थुडिष्यथः स्थुडिष्यथ स्थुडिष्यामि स्थुडिष्यावः स्थुडिष्यामः लोटी स्थुडतु स्थुडतात् स्थुडतां स्थुडन्तु स्थुडस्थुडतात् स्थुडतं स्थुडत स्थुडानि स्थुडाव स्थुडाम लङि अस्थुडत् अस्थुडताम् अस्थुडन् अस्थुडः अस्थुडतम् अस्थुडत अस्थुडम् अस्थुडाव अस्थुडाम विधिलिङि स्थुडेत् स्थुडेतां स्थुडेयुः स्थुडेः स्थुडेतं स्थुडेत स्थुडेयं स्थुडेव स्थुडेम आशीलिङि स्थुड्यात् स्थुड्यास्तां स्थुड्यासुः स्थुड्याः स्थुड्यास्तं स्थुड्यास्त स्थुड्यासं स्थुड्यास्व स्थुड्यास्म लुङि अस्थुडीत् अस्थुडिष्टाम् अस्थुडिषुः अस्थुडीः अस्थुडिष्टम् अस्थुडिष्ट अस्थुडिशम् अस्थुडिष्व अस्थुडिष्म लृङि अस्थुडिष्यत् अस्थुडिष्यताम् अस्थुडिष्यन् अस्थुडिष्यः अस्थुडिष्यतम् अस्थुडिष्यत अस्थुडिष्यम् अस्थुडिष्याव अस्थुडिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे किं कथयति खुड छुड इत्येके केषाञ्चन मते एवमपि इमानि एतद्धातुद्वयम् अत्र एवं रीत्या एतद्धातुद्वयमपि पठ्यते। खुड इत्यस्य नाम मतान्तरे खुडति खुडतः खुडन्ति खुडसि खुडथः खुडथः खुडामि खुडावः खुडामः लिटि चुखोड चुखुडतुः चुखुडुः चुखुडिथ चुखुडथुः चुखुड चुखोड चुखुडिव चुखुडिम सम्यक् ततः लुटि खुडिता खुडितारौ खुडितारः खुडितासि खुडितास्थः खुडितास्थ खुडितास्मि खुडितास्वः खुडितास्मः लृटि खुडिष्यति खुडिष्यतः खुडिष्यन्ति खुडिष्यसि खुडिष्यथः खुडिष्यथ खुडिष्यामि खुडिष्यावः खुडिष्यामः लोटि खुडतु खुडतात् खुडतां खुडन्तु खुड खुडतात् खुडतं खुडत खुडानि खुडाव खुडाम लङि अखुडत् अखुडताम् अखुडन् अखुडः अखुडतम् अखुडत अखुडम् अखुडाव अखुडाम विधिलिङि खुडेत् खुडेतां खुडेयुः खुडेः खुडेतं खुडेत खुडेयं खुडेव खुडेम आशीलिङि खुड्यात् खुड्यास्तां खुड्यासुः खुड्याः खुड्यास्तं खुड्यास्ता खुड्यासं खुड्यास्व खुड्यास्म लुङि अखुडीत् अखुडिष्टाम् अखुडिषुः अखुडीः अखुडिष्टम् अखुडिष्ट अखुडिशम् अखुडिष्व अखुडिष्म लृङि अखुडिष्यत् अखुडिष्यताम् अखुडिष्यन् अखुडिष्यः अखुडिष्यतम् अखुडिष्यत अखुडिष्यम् अखुडिष्याव अखुडिष्याम इति मतभेदेन भवति। छुड इत्यस्य अपि रूपाणि वदामः। छुडति छुडतः छुडन्ति छुडसि छुडथः छुडथ छुडामि छुडावः छुडामः लिटि चुच्छोड चुच्छुडतुः चुच्छुडुः चुच्छोडिथ नैव चुच्छुडिथ चुच्छुडथुः चुच्छुड चुच्छोड चुच्छुडिव चुच्छुडिम लुटि छुडिता छुडितारौ छुडितारः छुडितासि छुडितास्थः छुडितास्थ छुडितास्मि छुडितास्वः छुडितास्मः लृटि छुडिष्यति छुडिष्यतः छुडिष्यन्ति छुडिष्यसि छुडिष्यथः छुडिष्यथ छुडिष्यामि छुडिष्यावः छुडिष्यामः लोटि छुडतु छुडतात् छुडतां छुडन्तु छुड छुडतात् छुडतं छुडत छुडानि छुडाव छुडाम लङि अछुडत् अछुडताम् अछुडन् अछुडः अछुडतम् अछुडत अछुडम् अछुडाव अछुडाम वस्तुतः छेच इति तुगागमः अपि सर्वत्र वक्तव्यः अतः अछुडत् अछुडताम् इत्याद्येवं वक्तव्यम् विधिलिङि छुडेत् छुडेतां छुडेयुः छुडेः छुडेतं छुडेत छुडेयं छुडेव छुडेम आशीर्लिङि छुड्यात् छुड्यास्तां छुड्यासुः छुड्याः छुड्यास्तं छुड्यास्ता छुड्यासं छुड्यास्व छुड्यास्म लुङि अच्छुडीत् अच्छुडिष्टाम् अच्छुडिषुः अच्छुडीः अच्छुडिष्टम् अच्छुडिष्ट अच्छुडिशम् अच्छुडिष्व अच्छुडिष्म लृङि अच्छुडिष्यत् अच्छुडिष्यताम् अच्छुडिष्यन् अच्छुडिष्यः अच्छुडिष्यतम् अच्छुडिष्यत अच्छुडिष्यम् अच्छुडिष्याव अच्छुडिष्याम इति मतभेदेन अत्र खुडछुड इत्यनयोः रूपाणि भवन्ति। अग्रे स्फुर इति धातुः अस्ति। तं धातुं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। व्याख्यायाम् अद्य या कापि पङ्क्तिः नागता मूले एव अस्माभिः सर्वं विचारितमस्ति। एवञ्च अस्माकं क्रमे तत्र तुदादिप्रकरणस्य अस्य षष्ठः पाठः सम्पन्नतां गतः। अग्रिमे पाठे पुनः उपस्थिताः भवामः। नमः सर्वेभ्यः श्रोतृभ्यः।